नमांसि मित्राणि। सिद्धांत कौमुद्याः द्वादि प्रकरण पाठे अद्य षट्त्रिंशदधिकशततमे भवतां सर्वेषां श्रोतॄणां स्वागतम् अस्ति। विगते पाठे अक्षु व्याप्तौ इति धातोः विशिष्टानि रूपाणि साधितानि अपि सर्वेषु च अलकारेषु सर्वाणि रूपाणि निगदितानि अपि। तत्र कानिचन रूपाणि ग्रन्थेऽपि लिखितानि सन्ति। यथा अक्ष्णोति, अक्ष्णुतः, अक्ष्णुवन्ति इति स्नु प्रत्यय पक्षे लटि, अक्षति, अक्षतः, अक्षन्ति इति शप प्रत्यय पक्षे लटि, आनक्ष, आनक्षिथ, आनष्ठ इति लिटि इडागम विकल्पम दर्शयितुम् आनक्षिथ इति इट् पक्षे आनष्ठ इति इडभावे रूपं प्रदर्शितम्। लुटि अक्षिता अष्टा प्रथमं रूपम् इट् पक्षे, द्वितीयम् इडभाव पक्षे। लृटि अक्षिष्यति इति इडागम पक्षे रूपम् उक्तम्। ततः इडभाव पक्षे रूपं दर्शयति अक्ष्यति, तत्र सिद्धिं वदति स्कुः इति कलोपः। क्ष इति संयोगादेः ककारस्य स्कुः संयोगाद्योरन्ते च इति लोपो भवति। षढोः कः षि धात्ववयव षकारस्य ककारादेशो भवति। ककार षकार योगे षकारे अक्ष्यति इति रूपम्। दृति लकारे इडागमा भाव पक्षे। अक्ष्णोतु लोटि रूपं प्रथम पुरुषैक वचने, अक्ष्णुहि मध्यम पुरुषैक वचने। तत्र संयोग पूर्वत्वात् हेर्लुक् न भवति। उकारः धात्ववयवः यः अस्ति सः संयोग पूर्वः अस्ति, तस्मात् कारणात् उकारात् परस्य हेर्लुक् न भवति। अक्ष्णवानि उत्तम पुरुषैक वचने आडागमे गुणे अवादेशे रूपं भवति। आक्ष्णोत् लङि लकारे प्रथम पुरुषैक वचने श्नु प्रत्यय पक्षे। आक्ष्णवम् उत्तम पुरुषैक वचने मिपः अमादेशे गुणे अवादेशे आक्ष्णवम् इति रूपं श्नु प्रत्यय पक्षे। अक्ष्णुयात् विधिलिङि श्नु प्रत्यय पक्षे। अक्ष्णुयुः प्रथम पुरुष बहुवचने या इति आकारस्य उसश्च उकारस्य उस्य पदान्तात् इति पररूपम् एकादेशो भवति। अक्ष्यात् आशीर्लिङि रूपम् ऊदित्वाद् वेट् लुङः लकारं वक्तुं लिखति, धातुः उदित वर्तते, तस्मात् लुङि सिचः इडागमो भवति विकल्पेन। इडागम पक्षे नेटि इति हलन्त लक्षणायाः वृद्धेर् निषेधे मांग पूर्वक प्रयोगे वृद्ध्यभावः स्पष्टं बोद्धुं शक्यते। अतः मांग पूर्वकः प्रयोगः लिखितः मा भवान् अक्षीत्। सर्वाणि रूपाणि वक्तुं शक्यन्ते मांग पूर्वकाणि। यथा प्रथम पुरुषैक वचने मा भवान् अक्षीत्, तथा प्रथम पुरुष द्विवचने मा भवन्तौ अक्षिष्टाम्, बहुवचने मा भवन्तः अक्षिषुः, मध्यम पुरुषैक वचने मा त्वम् अक्षीः, द्विवचने मा युवाम् अक्षिष्टम्, बहुवचने मा यूयम् अक्षिष्टः, उत्तम पुरुषैक वचने मा अहम् अक्षिषम्, उत्तम पुरुष द्विवचने मा आवाम् अक्षिष्व, उत्तम पुरुष बहुवचने मा वयम् अक्षिष्म।
एवं इडागमा भावे तो नेति इति निषेधः न प्रवर्तते, अतः हलन्त लक्षण वृद्धि भवति। तत्रापि वृद्धौ जातायां यद रूप वैशिष्ट्यं तद दर्शयितुं मांग पूर्वकः एव प्रयोगः उक्तः। किमुक्तम्? इडभावे तु मा भवान् आक्षेत्, द्विवचने मा भवन्तौ आष्टां, बहुवचने मा भवन्तः आक्षुः, मध्यम पुरुषैक वचने मा त्वम् आक्षीः, द्विवचने मा युवाम् आष्टम, बहुवचने मा यूयम् आष्ट, उत्तम पुरुषैक वचने मा अहम् आक्षम, द्विवचने मा आवाम आक्ष्व, बहुवचने मा वयम् आक्ष्मः। मांगः प्रयोगाभावे तु रूप भेदः न भवति। अडागमे आटश्च इति वृद्धौ आक्ष इति रूपं भवति उभयत्रापि। इडागम पक्षे वृद्ध्य भावेपि इडागमा भावे वृद्धौ सत्याम अपि। लिंगितु रूपाणि उक्तानि एव सर्वाणि य एव। अग्रे तक्षु त्वक्षु तनुकरणे, तनुकरणे अर्थे एतौ धातु वर्तेते। तनुकरणं नाम अतनुः, तनुः क्रियते इति तनु क्रियते। स्थूलं यद वस्तु तद तक्षणेन कृशः क्रियते, तदेव भवति तनुकरणम्। यथा तक्षा, तक्षणेन काष्ठं तनुकरोति, तनुकरोति इत्यर्थे प्रयोगो भवति तक्ष्णोति। तनुकरणे अर्थे एव तक्ष धातोः शपं बाधित्वा स्नुः विकर्णो भवति, अन्यस्मिन् अर्थे न भवति। सूत्रमस्ति तनुकरणे तक्षः, अर्थो भवति स्नुः स्याद् वा शप विषये। कर्तरि शप इति सूत्रात् कर्तरि इत्यनुवृत्तौ, सार्वधातुके यक इति सूत्रात् सार्वधातुके इत्यनुवृत्तौ, कर्तर्थे सार्वधातुके परे यह शप प्राप्तः तं बाधित्वा किं भवति तक्षः, तक्ष इत्यस्मात् धातोः। पुनः किमर्थकात् तनुकरणे, तनुकरणार्थकात्, तनुकरणे अर्थे वर्तमानः यह तक्ष धातुः, तस्मात् शपं बाधित्वा स्नुः विकर्णो भवति विकल्पेन। अक्षोन्यतरस्याम् इति सूत्रात् अन्यतरस्याम् इत्यनुवृत्तेः। अतः यथा अक्षधातोः तथैव अस्य तक्षधातोरपि सार्वधातुकेषु लकारेषु द्विविधं रूपं भवति, स्नु प्रत्यय विशिष्टं शप प्रत्यय विशिष्टं च। प्रथमं लटि स्नु प्रत्यय विशिष्टानि रूपाणि वक्तव्यानि तक्षणोति, तक्षणुतः, तक्षणुवन्ति, तक्षणोषि, तक्षणुथः, तक्षणुथ, तक्षणोमि, तक्षणुवः, तक्षणुमः। यथा अक्षधातोः तथैव तक्षधातोः। स्नुः विकल्पे न भवति, स्नु प्रत्ययाभावे शपि तक्षति, तक्षता, तक्षन्ति, तक्षसि, तक्षथा, तक्षथा, तक्षामि, तक्षावः, तक्षामः। तनुकरणे अर्थे एव भवति स्नुः प्रत्ययः, तदर्थं वाक्यं लिखितमस्ति तक्षणोति तक्षति वा
काष्ठम तक्षा, हिंदी भाषायां बढ़ई इत्युच्यते। यह काष्ठम तक्षति, तनु करोति, हिंदी भाषायां उच्यते रंधा, रंधा देता है। एवं प्रकारेण रंधां ददति। यह तेन यह उपरि उपरि त्वक् भवति, सः पृथक् भवति। काष्ठं तनु जायते। शप् प्रत्ययः तु तनुकरणे अर्थे अपि भवति, अन्येष्वपि अर्थेषु भवति। परं स्नु प्रत्ययः केवलं तनुकरणे एव अर्थे भवति, अन्येषु अर्थेषु न भवति। प्रत्युदाहरणम् अपि दास्यति अग्रे। तनुकरणे किं सूत्रे तनुकरणे तक्षः इत्यत्र तनुकरणे इति किमर्थम् उक्तं? तक्षः इत्येव सूत्रेताम्। तर्हि प्रत्युदाहरति वाग्भिः संतक्षति, अत्र स्नुः न भवति। यतोहि अत्र तक्ष धातोः तनुकरणम् अर्थः नास्ति, अपितु भर्त्सनम् अर्थः अस्ति। वाग्भिः वचनैः संतक्षति अर्थात भर्त्सयति, भर्त्सनं करोति। अतः अत्र भर्त्सने अर्थे शबेव भवति, न तु स्नुः। लटि रूपाणि उक्तानि। लिटि ततक्ष, ततक्षतुः, ततक्षुः, ततक्षिथ, ततष्ठ। धातुः उदित अस्ति, उदित्वात् बलादेः आर्धातुकस्य इड् विकल्पो भवति। इडागम पक्षे ततक्षिथ, इडागमा भावे ततष्ठ। क्ष इति संयोगस्य आदेः ककारस्य स्कोः संयोगाद्योरन्ते च इति लोपो भवति। षकार योगे ठकारस्य ष्टुत्वेन ठकारो भवति। अतः ततष्ठ इति रूपं जायते। मध्यम पुरुष द्विवचने ततक्षतुः, बहुवचने ततक्ष। उत्तम पुरुषे त्रिषु वचनेषु ततक्ष, ततक्षिव, ततक्ष्व, ततक्षिम, ततक्ष्म इडागम विकल्पेन। लुटि इडागम पक्षे तक्षिता, तक्षितारौ, तक्षितारः, तक्षितासि, तक्षितास्थः, तक्षितास्थः, तक्षितास्मि, तक्षितास्वः, तक्षितास्मः। इडागमा भावे तष्टा, तष्टारौ, तष्टारः, तष्टासि, तष्टास्थः, तष्टास्थः, तष्टास्मि, तष्टास्वः, तष्टास्मः। संयोगादि ककार लोपे षकार योगे तकारस्य ष्टुत्वे रूपं भवति। एवमेव लृटि इडागम पक्षे तक्षिष्यति, तक्षिष्यतः, तक्षिष्यन्ति, तक्षिष्यसि, तक्षिष्यथः, तक्षिष्यथः, तक्षिष्यामि, तक्षिष्यावः, तक्षिष्यामः। इडागमा भावे तक्ष अग्रे स्यति इत्येवं वर्तते। संयोगादेः ककारस्य लोपो भवति। षकारस्य षडोः कहसि, सकारे परे कत्वं भवति। ककारात् परस्य प्रत्ययावयव सकारस्य षत्वं भवति। कस वर्णयो योगे क्ष इति वर्णः जायते। तर्हि रूपं भवति तक्ष्यति, तक्ष्यतः, तक्ष्य, तक्ष्यन्ति, तक्ष्यसि, तक्ष्यथः, तक्ष्यथ, तक्ष्यामि, तक्ष्यावः, तक्ष्यामः। अग्रे लोटि स्नु प्रत्ययः विकल्पेन। स्नु प्रत्यय पक्षे तक्ष्णोतु, तक्ष्णुतात्, तक्ष्णुतां, तक्ष्णुवन्तु, तक्ष्णुहि, तक्ष्णुतात्, तक्ष्णुतं, तक्ष्णुतः, तक्ष्णवानि, तक्ष्णवाव, तक्ष्णवाम। पक्षे शपि तक्षतु, तक्षतात्, तक्षतां, तक्षन्तु, तक्ष, तक्षतात्, तक्षतं, तक्षत, तक्षाणि, तक्षाव, तक्षाम। लङि स्नु प्रत्यय पक्षे अतक्ष्णोत, अतक्ष्णुताम, अतक्ष्णुवन,
अतक्ष्णो अतक्ष्णुतम अतक्ष्णुत अतक्ष्णवम अतक्ष्णुव अतक्ष्णुम शपि अतक्षत अतक्षताम अतक्षन अतक्षः अतक्षतम अतक्षत अतक्षम अतक्षाव अतक्षाम विधिलिंगी स्नु प्रत्यय पक्षे तक्ष्णुयात् तक्ष्णुयाताम तक्ष्णुयुः तक्ष्णुयाः तक्ष्णुयातम तक्ष्णुयात तक्ष्णुयाम तक्ष्णुयाव तक्ष्णुयाम स्नु प्रत्ययाभावे शपि तक्षेत तक्षेताम तक्षेयुः तक्षेः तक्षेतम तक्षेत तक्षेयम तक्षेव तक्षेम आशीर्लिंगी तक्षात् तक्षास्ताम तक्षासु तक्षाः तक्षास्तम तक्षास्त तक्षासम तक्षास्व तक्षास्म लुङि सिचः इडागमो भवति विकल्पेन धातोः उदित्वात् इडागम पक्षे वदब्रज हलन्तस्याचः इति हलन्त लक्षणायाः प्राप्तायाः वृद्धेः नेति इति निषेधो भवति अकारस्य वृद्धिर् न भवति अतः रूपं भवति अतक्षीत अतक्षिष्टाम अतक्षिषुः अतक्षीः अतक्षिष्टम अतक्षिष्ट अतक्षिषम अतक्षिष्व अतक्षिष्म इडागमा भावे तु नेति इति निषेधः न प्रवर्तते अर्थात वदब्रज हलन्तस्य अचः इति धातोः अचः अकारस्य वृद्धिर्भवति अकारस्य वृद्धिः आकारो भवति ततः इडागमा भाव पक्षे रूपं भवति अताक्षीत अताष्टाम अताक्षुः अताक्षीः अताष्टम अताष्ट अताक्षम अताक्ष्व अताक्ष्म रूपाणि लिखितानि सन्ति लुङि अतक्षित अतक्षिष्टाम अतक्षिषुः इडागम पक्षे अताक्षित अताष्टाम अताक्षुः इडागमा भाव पक्षे लिङि इडागम पक्षे अतक्षिष्यत अतक्षिष्यताम अतक्षिष्यन् अतक्षिष्यः अतक्षिष्यतम अतक्षिष्यत अतक्षिष्यम अतक्षिष्याव अतक्षिष्याम इडागमा भावे अतक्ष्यत अतक्ष्यताम अतक्ष्यन् अतक्ष्यः अतक्ष्यतम अतक्ष्यत अतक्ष्यम अतक्ष्याव अतक्ष्याम तनुकरणे किं भाग्भिः संतक्षति अर्थः उक्त एव संतक्षति इत्यस्य अर्थः उक्तः भर्त्सयति इत्यर्थः एवं प्रकारेण तक्ष धातोः रूपाणि उक्तानि तत्र त्वक्ष धातुः अपि वर्तते उदित उदित्वात् इति विकल्पस्तु भविष्यति बलादेः आर्धातुकस्य किन्तु त्वक्ष धातोः श्नुः न भवति श्नुः प्रत्ययस्तु तक्ष धातोरेव भवति त्वक्ष धातोः न भवति अतः सार्वधातुकेषु लकारेषु अस्य त्वक्ष धातोः एकैकम् एव रूपम् यथा लटि त्वक्षति त्वक्षतः त्वक्षन्ति त्वक्षसि त्वक्षथः त्वक्षथ त्वक्षामि त्वक्षावः त्वक्षामः लिटि यत्र इडागम प्रसंगः तत्र विकल्पेन भवति थलि व म प्रत्यययोः तत्र द्विविधं रूपम् अन्येषु प्रत्ययेषु एकैकं रूपं यथा तत्त्वक्ष तत्त्वक्षतुः तत्त्वक्षुः तत्त्वक्षिथ तत्त्वष्ठ तत्त्वक्षतुः तत्त्वक्ष तत्त्वक्ष तत्त्वक्षिव तत्त्वक्ष्व तत्त्वक्षिम तत्त्वक्ष्म एवमेव लुटि इडागम पक्षे त्वक्षिता इडागमा भावे त्वष्टा लृटि इडागम पक्षे त्वक्षिष्यति इडागमा भावे त्वक्ष्यति लोटि त्वक्षतु लङि अत्वक्षत विधिलिङि त्वक्षेत आशीर्लिङि त्वक्ष्यात् लुङि अत्वक्षीत
हाँ? इडागम पक्षे अत्वक्षीत, इडागमा भावे अत्वाक्षीत, लृङि अत्वक्षिष्यत अत्वक्ष्यत एवं त्वक्ष धातु रूपाणि। अग्रे उक्ष सेचने, उक्ष धातु अस्ति सेचने अर्थे, आर्द्रीकरणे अर्थे। जलेन सिंचति, सिंचति इत्यर्थे प्रयोगो भवति उक्षति। उक्ष धातु लटि उक्षति, लिटि इजादि गुरुमत्वात् आम प्रत्ययो भवति। क्रिलिट् भूलिट् अस्लिट् इत्येतेषाम् अनुप्रयोगे उक्षाञ्चकार उक्षां बभूव उक्षामासः। लुटि उक्षिता, लिटि उक्षिष्यति, लोटि उक्षतु, लङि औक्षत, आडागमे आटश्च इति आकारस्य उकारस्य च वृद्धौ औकारे औक्षत। विधिलिङि उक्षेत, आशीर्लिङि उक्ष्यात्, लुङि औक्षीत, लृङि औक्षिष्यात्। अग्रे धातुरस्ति रक्ष पालने, अयं धातुः प्रचुर प्रयोग विषयः। रक्ष धातुः प्रयोगः प्राचुर्येण भवति रक्षणे अर्थे। यथा अवधातोः, अवधातोः प्रयोगो भवति, तथैव रक्ष धातोः, तथैव पा धातोः पारक्षणे अपि अस्ति। चन्द्रशेखर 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 रक्ष माम्, प्रसिद्धा स्तुतिः वर्तते। शंकरे आश्रमे प्रतिदिनं गीयते, सायंकाले भवन्तः शृण्वन्ति। रक्षणार्थकस्य रक्ष धातोः रूपाणि रक्षति, ररक्ष, रक्षिता, रक्षिष्यति, रक्षतु, अरक्षत, रक्षेत, रक्ष्यात्, अरक्षीत, अरक्षिष्यात्। सेठ वर्तते नित्यम्, अतः इति परे हलन्तलक्षणायाः वृद्धेः नेति इति निषेधो भवति। वृद्धि निषेधे अरक्षीत इति एकमेव रूपं भवति। अणिक्ष धातुः अस्ति, अणिक्ष चुम्बने, वक्त्र संयोगे, चुम्बनं नाम वक्त्र संयोगः। तत्र अणिक्ष अणोपदेश धातुः वर्तते। अणोनः इति अणकारस्य नकारादेशो भवति। धातुः भवति निक्ष, निक्षति, निनिक्षा, निक्षिता, निक्षिष्यति, निक्षतु, अनिक्षत, निक्षेत, निक्ष्यात्, अनिक्षीत, अनिक्षिष्यात्। प्रणिक्षति णोपदेश फलं दर्शयति, धातुः णोपदेशः अस्ति, अतः प्र इति उपसर्गात् परस्य धातोर्नकारस्य उपसर्गाद समासेपि अणोपदेशस्य इति सूत्रेण अणत्वम् अणकारादेशो भवति। प्राणिक्षति। अग्रे त्रिक्ष, त्रिक्ष अस्ति, स्पष्टं न दृश्यते। त्रिक्ष, स्त्रिक्ष, अणक्ष गतौ, गत्यर्थकाः धातवः सन्ति। त्रिक्ष धातोः रूपाणि त्रिक्षति, तत्त्रिक्ष, त्रिक्षिता, त्रिक्षिष्यति, त्रिक्षतु, अत्रिक्षात्, त्रिक्षेत, त्रिक्ष्यात्, अत्रिक्षेत, अत्रिक्षिष्यात्। एवं स्त्रिक्ष धातोः स्त्रिक्षति, तस्त्रिक्ष, स्त्रिक्षिता, स्त्रिक्षिष्यति, स्त्रिक्षतु, अस्त्रिक्षत, स्त्रिक्षेत, स्त्रिक्ष्यात्, अस्त्रिक्षीत, अस्त्रिक्षिष्यात्। अणक्ष धातोः रूपम् अयम् अणोपदेशः, अणकारस्य नकारः आदेशो भवति। नक्षति, ननक्ष, नक्षिता, नक्षिष्यति, नक्षतु, अनक्षत,
नक्षेत नक्ष्यात अनक्षित अनक्षिष्यात्। अग्रे वक्ष रोषे, रोषे अर्थे वक्ष धातु अस्ति संघाते इत्येके केचन संघाते अर्थे अपि वदन्ति रूपाणि वक्षति ववक्ष वक्षिता वक्षिष्यति वक्षतु अवक्षत वक्षेत वक्ष्यात् अवक्षित अवक्षिष्यत्। मृक्ष संघाते, संघाते अर्थे मृक्ष धातु अस्ति रूपाणि मृक्षति ममृक्ष मृक्षिता मृक्षिष्यति मृक्षतु अमृक्षत मृक्षेत मृक्ष्यात् अमृक्षित अमृक्षिष्यत्। मृक्ष इत्येके केचन मृक्ष इत्यस्य स्थाने मृक्ष धातुं वदन्ति तन्मते मृक्षति ममृक्ष मृक्षिता मृक्षिष्यति मृक्षतु अमृक्षत मृक्षेत मृक्ष्यात् अमृक्षित अमृक्षिष्यात्। तक्ष त्वचने, पूर्वं त्वक्षु उदित आसीत् अयम् उदित उदित नास्ति अपितु अदित अस्ति। त्वचने अर्थे वर्तते त्वचनं किं भवति उच्यते त्वचनं संवरणं त्वचो ग्रहणं च संवरणम् अपि संकुचनम् अपि किंच त्वचो ग्रहणं त्वचः वल्कलस्य ग्रहणं परित्यागकरणम् अपि भवति त्वचनं। रूपाणि तक्षति ततक्ष तक्षिता तक्षिष्यति तक्षतु अतक्षत तक्षेत तक्ष्यात् अतक्षित अतक्षिष्यत्। अयं वेट्को नास्ति, अयमेव भेदः। अग्रे पक्ष परिग्रहे इत्येके केचन वदन्ति पक्ष धातु परिग्रहे अर्थे वर्तते रूपाणि पक्षति पपक्ष पक्षिता पक्षिष्यति पक्षतु अपक्षात् पक्षेत पक्ष्यात् अपक्षित अपक्षिष्यत्। सूर्क्ष आदरे रूपाणि सूर्क्षति सुसूर्क्ष सूर्क्षिता सूर्क्षिष्यति सूर्क्षतु असूर्क्षत सूर्क्षेत सूर्क्ष्यात् असूर्क्षित असूर्क्षिष्यत्। अनादरे इति तु क्वचित्कः अपपाठः, क्वचित् क्वचित् ग्रंथे अनादरे अर्थे अयं धातुः पठितः अस्ति किन्तु सः पाठः शुद्धः नास्ति, अपपाठः विकृतः पाठः इति एतेषां मतम्। अवज्ञावहेलनमसूर्क्षणम् इत्यमरः, अमरकोशे वर्तते अवज्ञा अवहेलनम असूर्क्षणम, असूर्क्षणम अनादरम। सूर्क्ष धातो अनादरः अर्थः नास्ति, यदि सूर्क्ष धातो अर्थः अनादरः स्यात् तर्हि सूर्क्षणम अनादरम, अनादर पर्यायः सूर्क्षणम इति उच्यते कोशे, किन्तु कोशे असूर्क्षणम अनादर पर्यायः उक्तः, तेन किं सिद्ध्यति सूर्क्ष धातोः अर्थः आदरः अस्ति न तु अनादरः। भवतु अत्रैव स्यात् पाठविरामः। ओम शांति शांति शांति।